अथ नवमोऽध्यायः। श्रीशुक उवाच श्रीशुक उवाच आत्ममायामृते राजन् परस्यानुभवात्मनः न घटेतार्थसम्बन्धः स्वप्नद्रष्टुरिवाञ्जसा बहुरूपैवा भाति मायया बहुरूपया रममाणो गुणेश्वस्य ममाहमिति मन्यते यर्हि वावमहिं निस्वे परस्मिन् कालमाययोः रमेत गतसम्मोहः त्यक्त्वोदास्ते तदोभयम् आत्मतत्त्वविशुद्ध्यर्थम् यदाह भगवानृतम् ब्रह्मणे दर्शयन् रूपम् अव्यलीकव्रतादृतः सादिदेवो जगताम् परो गुरुः स्वधिष्ण्यम् आस्ताय ससृक्ष्ययैक्षत ताम् नाध्यगच्छत् दृशमत्र सम्मताम् प्रपञ्चनिर्माणविधिः यया भवेत् सचिन्तयन् द्व्यक्षरमेकदाम्भसि उपाशृणोत् द्विर्गदितं वचो विभुः स्पर्शेषु यच्छोडशम् एकविंशम् निष्किञ्चनानाम् नृपा यद्दनम् विदुः निशम्य तद्वक्त्रदिदृक्षया दिशो विलोक्य तत्रान्यतपश्यमानः स्वधिष्ण्यमास्ताय विमृश्य तद्हितम्
स्वधिष्ण्यमास्ताय विमृश्य तद्हितम् तपस्युपादिष्ट इवादधे मनः तपस्युपादिष्ट इवादधे मनः तपस्युपादिष्ट इवादधे मनः दिव्यम् सहस्राब्दम् अमोघदर्शनो दिव्यम् सहस्राब्दम् अमोघदर्शनो दिव्यम् सहस्राब्दम् अमोघदर्शनो जितानिलात्मा विजितो भयेन्द्रियः जितानिलात्मा विजितो भयेन्द्रियः जितानिलात्मा विजितो भयेन्द्रियः अतप्यत स्माखिललोकतापनम् अतप्यत स्माखिललोकतापनम् अतप्यत स्माखिललोकतापनम् तपः तपीयाम् स्तपताम् समाहितः तपः तपीयाम् स्तपताम् समाहितः तपः तपीयाम् स्तपताम् समाहितः तस्मै स्वलोकम् भगवान् सभाजितः तस्मै स्वलोकम् भगवान् सभाजितः तस्मै स्वलोकम् भगवान् सभाजितः सन्दर्शयामास परम् न यत्परम् सन्दर्शयामास परम् न यत्परम् सन्दर्शयामास परम् न यत्परम् व्यपेत संक्लेश विमोह साध्वसम् व्यपेत संक्लेश विमोह साध्वसम् व्यपेत संक्लेश विमोह साध्वसम् स्वदृष्टवद्भिः विबुधैरभिष्टुतम् स्वदृष्टवद्भिः विबुधैरभिष्टुतम् स्वदृष्टवद्भिः विबुधैरभिष्टुतम् प्रवर्तते यत्र रजस्तमस्तयोः प्रवर्तते यत्र रजस्तमस्तयोः प्रवर्तते यत्र रजस्तमस्तयोः सत्त्वम् च मिश्रम् न च कालविक्रमः सत्त्वम् च मिश्रम् न च कालविक्रमः सत्त्वम् च मिश्रम् न च कालविक्रमः न यत्र माया किमुता परे हरेः न यत्र माया किमुता परे हरेः न यत्र माया किमुता परे हरेः अनुव्रता यत्र सुरासुरार्चिताः अनुव्रता यत्र सुरासुरार्चिताः अनुव्रता यत्र सुरासुरार्चिताः श्यामावदाता शतपत्रलोचनाः श्यामावदाता शतपत्रलोचनाः श्यामावदाता शतपत्रलोचनाः पिशङ्गवस्त्राः सुरुचः सुपेशसः पिशङ्गवस्त्राः सुरुचः सुपेशसः पिशङ्गवस्त्राः सुरुचः सुपेशसः सर्वे चतुर्बाहव उन्मिषन् सर्वे चतुर्बाहव उन्मिषन् सर्वे चतुर्बाहव उन्मिषन् मणिप्रवेकनिष्काभरणाः सुवर्चसः मणिप्रवेकनिष्काभरणाः सुवर्चसः मणिप्रवेकनिष्काभरणाः सुवर्चसः प्रबालवैदूर्यमृणालवर्चसः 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 परिस्फुरत्कुण्डलमौलिमालिनः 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 ब्राजिष्णुभिर्यः परितो विराजते ब्राजिष्णुभिर्यः परितो विराजते ब्राजिष्णुभिर्यः परितो विराजते लसद्विमानावलिभिर्महात्मनाम् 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 विद्योतमानः प्रमदोत्तमाद्युभिः विद्योतमानः
प्रमदोस्तमाद्युभिः विद्योतमानः प्रमदोस्तमाद्युभिः सविद्युदभ्रावलिभिः यता नभः सविद्युदभ्रावलिभिः यता नभः सविद्युदभ्रावलिभिः यता नभः श्रीर्यत्र रूपिणी बुरुगाय पादयोः श्रीर्यत्र रूपिणी बुरुगाय पादयोः श्रीर्यत्र रूपिणी बुरुगाय पादयोः करोति मानं बहुधा विभूतिभिः करोति मानं बहुधा विभूतिभिः करोति मानं बहुधा विभूतिभिः प्रेङ्कं श्रुताया कुसुमाकरानुगैः प्रेङ्कं श्रुताया कुसुमाकरानुगैः प्रेङ्कं श्रुताया कुसुमाकरानुगैः विगीयमाना प्रियकर्म गायति विगीयमाना प्रियकर्म गायति विगीयमाना प्रियकर्म गायति ददर्श तत्राखिल सात्वतां पतिं ददर्श तत्राखिल सात्वतां पतिं ददर्श तत्राखिल सात्वतां पतिं श्रियः पतिं यज्ञपतिं जगत्पतिं श्रियः पतिं यज्ञपतिं जगत्पतिं श्रियः पतिं यज्ञपतिं जगत्पतिं सुनन्दनन्दप्रबलार्हणादिभिः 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 स्वपार्षदमुख्यैः परिसेवितं विभुम् स्वपार्षदमुख्यैः परिसेवितं विभुम् स्वपार्षदमुख्यैः परिसेवितं विभुम् भृत्यप्रसादाभिमुखं दृगासवम् भृत्यप्रसादाभिमुखं दृगासवम् भृत्यप्रसादाभिमुखं दृगासवम् प्रसन्नहासारुणलोचनाननम् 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 किरीटिनं कुण्डलिनं चतुर्भुजम् किरीटिनं कुण्डलिनं चतुर्भुजम् किरीटिनं कुण्डलिनं चतुर्भुजम् पीताम्बरं वक्षसि लक्षितं श्रियाम् पीताम्बरं वक्षसि लक्षितं श्रियाम् पीताम्बरं वक्षसि लक्षितं श्रियाम् अद्यर्हणीयासनम् आस्तितं परम् अद्यर्हणीयासनम् आस्तितं परम् अद्यर्हणीयासनम् आस्तितं परम् वृतं चतुष्षोडश पञ्चशक्तिभिः वृतं चतुष्षोडश पञ्चशक्तिभिः वृतं चतुष्षोडश पञ्चशक्तिभिः युक्तं भगैस्वैः इतरत्र चाध्रुवैः युक्तं भगैस्वैः इतरत्र चाध्रुवैः युक्तं भगैस्वैः इतरत्र चाध्रुवैः स्वयेव धामन् रममाणम् ईश्वरम् स्वयेव धामन् रममाणम् ईश्वरम् स्वयेव धामन् रममाणम् ईश्वरम् तद्दर्शनाह्लादपरिप्लुतान्तरो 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 हृष्यत्तनुः प्रेमभराश्रुलोचनः हृष्यत्तनुः प्रेमभराश्रुलोचनः हृष्यत्तनुः प्रेमभराश्रुलोचनः ननाम पादाम्बुजम् अस्य विश्वसृक् ननाम पादाम्बुजम् अस्य विश्वसृक् ननाम पादाम्बुजम् अस्य विश्वसृक् यत्पारमहंसेन पथादिगम्यते यत्पारमहंसेन पथादिगम्यते
यत्पारमहंस्येन पथाधिगम्यते तं प्रीयमाणं समुपस्थितं तदा तं प्रीयमाणं समुपस्थितं तदा तं प्रीयमाणं समुपस्थितं तदा प्रजाविसर्गे निजशासनार्हणम् प्रजाविसर्गे निजशासनार्हणम् प्रजाविसर्गे निजशासनार्हणम् भवाश ईषत्स्मितशोचिषा गिरा भवाश ईषत्स्मितशोचिषा गिरा भवाश ईषत्स्मितशोचिषा गिरा प्रियः प्रियम् प्रीतमनाः करे स्पृशन् प्रियः प्रियम् प्रीतमनाः करे स्पृशन् प्रियः प्रियम् प्रीतमनाः करे स्पृशन् श्रीभगवानुवाच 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 त्वयाहं तोषितः सम्यक् त्वयाहं तोषितः सम्यक् त्वयाहं तोषितः सम्यक् वेदगर्भसि सृक्षया वेदगर्भसि सृक्षया वेदगर्भसि सृक्षया चिरं भृतेन तपसा चिरं भृतेन तपसा चिरं भृतेन तपसा दुस्तोषः कूटयोगिनाम् दुस्तोषः कूटयोगिनाम् दुस्तोषः कूटयोगिनाम् वरं वरय भद्रं ते वरं वरय भद्रं ते वरं वरय भद्रं ते वरेशं माभिवाञ्छितं वरेशं माभिवाञ्छितं वरेशं माभिवाञ्छितं ब्रह्मन् श्रेयः परिश्रामः ब्रह्मन् श्रेयः परिश्रामः ब्रह्मन् श्रेयः परिश्रामः पुंसो मद्दर्शनावधिः पुंसो मद्दर्शनावधिः पुंसो मद्दर्शनावधिः मनीषितानुभावोऽयम् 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 मम लोकावलोकनम् मम लोकावलोकनम् मम लोकावलोकनम् यदुपश्रुत्य रहसि यदुपश्रुत्य रहसि यदुपश्रुत्य रहसि चकर्त परमं तपः चकर्त परमं तपः चकर्त परमं तपः प्रत्यादिष्टं मया तत्र प्रत्यादिष्टं मया तत्र प्रत्यादिष्टं मया तत्र त्वयि कर्म विमोहिते त्वयि कर्म विमोहिते त्वयि कर्म विमोहिते तपो मे हृदयं साक्षात् तपो मे हृदयं साक्षात् तपो मे हृदयं साक्षात् आत्माहं तपसो नघा आत्माहं तपसो नघा आत्माहं तपसो नघा सृजामि तपसैवेदं सृजामि तपसैवेदं सृजामि तपसैवेदं ग्रसामि तपसा पुनः ग्रसामि तपसा पुनः ग्रसामि तपसा पुनः पिबर्मि तपसा विश्वम् पिबर्मि तपसा विश्वम् पिबर्मि तपसा विश्वम् वीर्यं मे दुश्चरं तपः वीर्यं मे दुश्चरं तपः वीर्यं मे दुश्चरं तपः ब्रह्मोवाच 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 भगवन् सर्वभूतानां भगवन् सर्वभूतानां भगवन् सर्वभूतानाम् अध्यक्षोऽवस्थितो गुहाम् अध्यक्षोऽवस्थितो गुहाम् अध्यक्षोऽवस्थितो गुहाम् वेदह्यप्रतिरुद्धेन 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 प्रज्ञानेन चिकीर्षितम् प्रज्ञानेन चिकीर्षितम् प्रज्ञानेन चिकीर्षितम् तथापि नाथमानस्य तथापि नाथमानस्य तथापि नाथमानस्य नाथनाथयनातितम् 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 परावरे यथा रूपे परावरे यथा रूपे
परावरे यथा रूपे जानीयां ते त्वरूपिणः जानीयां ते त्वरूपिणः जानीयां ते त्वरूपिणः यथात्ममायायोगेन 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 नानाशक्त्युपबृंहितम् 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 विलुम्पन् विसृजन् गृह्णन् विलुम्पन् विसृजन् गृह्णन् विलुम्पन् विसृजन् गृह्णन् बिभ्रदात्मानमात्मनाम् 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 क्रीडस्य मोघसङ्कल्प क्रीडस्य मोघसङ्कल्प क्रीडस्य मोघसङ्कल्प पूर्णनाभिर्यतोर्नुते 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 तथा तद्विषयां देहि तथा तद्विषयां देहि तथा तद्विषयां देहि मनीषां मयि माधव मनीषां मयि माधव मनीषां मयि माधव भगवत्शिक्षितमहं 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 करवाणिह्यतन्द्रितः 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 नेहमानः प्रजासर्गम् नेहमानः प्रजासर्गम् नेहमानः प्रजासर्गम् भद्येयम् यदनुग्रहात् भद्येयम् यदनुग्रहात् भद्येयम् यदनुग्रहात् यावत्सखा सख्युरिवेशते कृतः यावत्सखा सख्युरिवेशते कृतः यावत्सखा सख्युरिवेशते कृतः प्रजाविसर्गे विभजामि भोजनम् प्रजाविसर्गे विभजामि भोजनम् प्रजाविसर्गे विभजामि भोजनम् अविक्लवस्ते परिकर्मणि स्थितो अविक्लवस्ते परिकर्मणि स्थितो अविक्लवस्ते परिकर्मणि स्थितो मामे समुन्नद्दमदो अजमानिनः मामे समुन्नद्दमदो अजमानिनः मामे समुन्नद्दमदो अजमानिनः श्रीभगवानुवाच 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 ज्ञानं परमगुह्यं मे ज्ञानं परमगुह्यं मे ज्ञानं परमगुह्यं मे यद्विज्ञानसमन्वितम् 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 सरहस्यं तदङ्गं च सरहस्यं तदङ्गं च सरहस्यं तदङ्गं च गृहाणगदितं मया गृहाणगदितं मया गृहाणगदितं मया यावानहं यथा भावो यावानहं यथा भावो यावानहं यथा भावो यद्रूपगुणकर्मकः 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 तथैव तत्त्वविज्ञानम् तथैव तत्त्वविज्ञानम् तथैव तत्त्वविज्ञानम् अस्तु ते मदनुग्रहात् अस्तु ते मदनुग्रहात् अस्तु ते मदनुग्रहात् अहमेवासमेवाग्रे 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 नान्यद्यत्सदसत्परम् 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 पश्चादहम् यदेतच्च पश्चादहम् यदेतच्च पश्चादहम् यदेतच्च योऽवशिष्येत सोऽस्म्यहम् योऽवशिष्येत सोऽस्म्यहम् योऽवशिष्येत सोऽस्म्यहम् ऋतेऽर्थम् यत्प्रतीयेत ऋतेऽर्थम् यत्प्रतीयेत ऋतेऽर्थम् यत्प्रतीयेत न प्रतीयेत चात्मनि न प्रतीयेत चात्मनि
न प्रतीयेत चात्मनि तद्विद्यात् आत्मनो मायाम् तद्विद्यात् आत्मनो मायाम् तद्विद्यात् आत्मनो मायाम् यथा भासो यथा तमः यथा भासो यथा तमः यथा भासो यथा तमः यथा महान्ति भूतानि यथा महान्ति भूतानि यथा महान्ति भूतानि भूतेषूच्चावचेष्वनु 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 प्रविष्टान्यप्रविष्टानि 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 तथा तेषु न तेष्वहम् तथा तेषु न तेष्वहम् तथा तेषु न तेष्वहम् एतावदेव जिज्ञास्यम् एतावदेव जिज्ञास्यम् एतावदेव जिज्ञास्यम् तत्त्वजिज्ञासुनात्मनः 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 अन्वयव्यतिरेकाभ्याम् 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 यत्स्यात् सर्वत्र सर्वदा यत्स्यात् सर्वत्र सर्वदा यत्स्यात् सर्वत्र सर्वदा एतन्मतं समातिष्ठ एतन्मतं समातिष्ठ एतन्मतं समातिष्ठ परमेण समाधिना परमेण समाधिना परमेण समाधिना भवान् कल्पविकल्पेषु भवान् कल्पविकल्पेषु भवान् कल्पविकल्पेषु न विमुह्यति कर्हिचित् न विमुह्यति कर्हिचित् न विमुह्यति कर्हिचित् श्रीशुक उवाच श्रीशुक उवाच श्रीशुक उवाच सम्प्रदिश्यैवम् अजनो सम्प्रदिश्यैवम् अजनो सम्प्रदिश्यैवम् अजनो जनानाम् परमेष्टिनम् जनानाम् परमेष्टिनम् जनानाम् परमेष्टिनम् पश्यतस्तस्य तद्रूपम् पश्यतस्तस्य तद्रूपम् पश्यतस्तस्य तद्रूपम् आत्मनोऽन्यरुणधरिः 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 अन्तर्हितेन्द्रियार्थाय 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 हरये विहिताञ्जलिः हरये विहिताञ्जलिः हरये विहिताञ्जलिः सर्वभूतमयो विश्वम् सर्वभूतमयो विश्वम् सर्वभूतमयो विश्वम् ससर्जेदं सपूर्ववत् ससर्जेदं सपूर्ववत् ससर्जेदं सपूर्ववत् प्रजापतिः धर्मपतिः प्रजापतिः धर्मपतिः प्रजापतिः धर्मपतिः एकदा नियमान् यमान् एकदा नियमान् यमान् एकदा नियमान् यमान् भद्रं प्रजानामन्विच्छन् भद्रं प्रजानामन्विच्छन् भद्रं प्रजानामन्विच्छन् आतिष्ठत् स्वार्थकाम्यया आतिष्ठत् स्वार्थकाम्यया आतिष्ठत् स्वार्थकाम्यया तं नारदः प्रियतमो तं नारदः प्रियतमो तं नारदः प्रियतमो रिक्तादानामनुव्रतः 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 शुश्रूषमाणशीलेन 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 प्रश्रयेण दमेन च प्रश्रयेण दमेन च प्रश्रयेण दमेन च मायां विविदिशन् विष्णोः मायां विविदिशन् विष्णोः मायां विविदिशन् विष्णोः मायेशस्य महामुनिः मायेशस्य महामुनिः मायेशस्य महामुनिः महाभागवतो राजन् महाभागवतो राजन् महाभागवतो राजन् पितरं पर्यतोषयत्
पितरम् पर्यतोषयत् पितरम् पर्यतोषयत् तुष्टम् निशाम्य पितरम् तुष्टम् निशाम्य पितरम् तुष्टम् निशाम्य पितरम् लोकानाम् प्रपितामहम् लोकानाम् प्रपितामहम् लोकानाम् प्रपितामहम् देवर्षिः परिपप्रच्छ देवर्षिः परिपप्रच्छ देवर्षिः परिपप्रच्छ भवान् यन्मानुपृच्छति भवान् यन्मानुपृच्छति भवान् यन्मानुपृच्छति तस्माइदम् भागवतम् तस्माइदम् भागवतम् तस्माइदम् भागवतम् पुराणम् दशलक्षणम् पुराणम् दशलक्षणम् पुराणम् दशलक्षणम् प्रोक्तम् भगवता प्राह प्रोक्तम् भगवता प्राह प्रोक्तम् भगवता प्राह प्रीतः पुत्राय भूतकृत् प्रीतः पुत्राय भूतकृत् प्रीतः पुत्राय भूतकृत् नारदः प्राह मुनये नारदः प्राह मुनये नारदः प्राह मुनये सरस्वत्यास्तटे नृप सरस्वत्यास्तटे नृप सरस्वत्यास्तटे नृप ध्यायते ब्रह्म परमम् ध्यायते ब्रह्म परमम् ध्यायते ब्रह्म परमम् व्यासायामित तेजसे व्यासायामित तेजसे व्यासायामित तेजसे यदुताहम् त्वया पृष्टो यदुताहम् त्वया पृष्टो यदुताहम् त्वया पृष्टो वैराजात् पुरुषादिदम् वैराजात् पुरुषादिदम् वैराजात् पुरुषादिदम् यथासीत्तदुपाख्यास्ये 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 प्रश्नानन्यांश्च कृत्स्नशः प्रश्नानन्यांश्च कृत्स्नशः प्रश्नानन्यांश्च कृत्स्नशः इति श्रीमद्भागवते महापुराणे पारमहंस्याम् संहितायाम् द्वितीयस्कन्धे नवमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणम् गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।